रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानो विघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्ज्ञास्नपञ्जपति स विद्यावान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स सर्वं लभते अष्टो ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमासन्निधौ वा जप्त्या सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते ससर्वविद्भवति य एवं वेद इति उपनिषतु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टवागुं स्वस्तनूभिः वसेव देवहुतं ददायुः स्वस्ति न इन्द्रवृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। ॐ श्रीं ह्रीं क्लीं सौः शरवणभव वभणवरस सौः क्लीं ह्रीं श्रीं ॐ स्वाहा। ॐ श्रीं ह्रीं क्लीं सौः शरवणभव वभणवरस सौः क्लीं ह्रीं श्रीं ॐ स्वाहा।